दशमस्कन्धः अथाष्टषष्टितमोऽध्यायः 68th chapter रागं सोहिनी। श्रीशुक उवाच दुर्योधनसुतान् राजन् लक्ष्मणां समितिञ्जयः स्वयंवरस्तामहरत् साम्भोजाम्बवती सुतः कौरवा कुपिता ऊचुः दुर्विनीतोऽयमर्पकः कदर्थीकृत्य न कन्याम् अकामामहरत् बलात् पत्नीतेमं दुर्विनीतं किं करिष्यन्ति वृष्टयः ये अस्मत्प्रसादोपचितां दत्तां नो भुञ्जते बहिः निगृहीतं सुतं श्रुत्वा यद्येष्यन्तीह वृष्णयः भग्ननिर्पाशमं यान्ति प्राणाः इव सुसंयताः इति कर्णशलो भूरिः यज्ञकेतुः सुयोधनः साम्बमारेभिरे बद्धुं कुरु वृद्धानुमोदिताः दृष्ट्वानुधावतः साम्बोदार्तराष्ट्रान्नहारदः प्रगृह्य रुचिरं चापं दस्तु सिंहैवैकलः तं ते जिगृक्षवक्रुद्धाः तिष्ठ तिष्ठेति भाषिणः आसाद्य दन्विनो बाणैः कर्णाग्रण्य समाकिरन् सोपविद्धः कुरु श्रेष्ठ कुरु बेर्यदु नन्दनः नामृष्यत्तद् अचिन्त्यार्भः सिंह क्षुद्रमृगैरिव विस्फूर्य रुचिरं चापं सर्वान् विव्याधसायकैः कर्णादीन् षड्रथान् वीरान् तावद्भिः युगपत्पृथक् चतुर्भिः चतुरो वाहन एकैकेन च सारथीन् रतिनस्य महेश्वासान् तस्य दत्तेभ्य पूजयन् तं तु ते विरथं चक्रुः चत्वारः चतुरो हयान् एकस्तु सारथिं जज्ञे चिच्छेदान्यशरासनं तं बद्ध्वा विरथीकृत्य कृष्णेन कुरवो युधे कुमारं स्वस्य कन्यां च स्वपुरं जयिनो विशन् तच्छ्रुत्वा नारदोक्तेन राजन् सञ्जातमन्यवः कुरून् प्रत्युद्यमं चक्रुः उग्रसेनः प्रचोदिताः सान्त्वयित्वा तु तान् रामः सन्नद्धान् वृष्टिपुङ्गवान् नैषत् कुरूणां वृष्टीनां कलिं कलिमलापः जगाम हस्तिनपुरं रतेनादित्यवर्चसा ब्राह्मणैः कुलवृद्धैश्च वृतश्चन्द्रैव ग्रहैः गत्वा गजाह्वयं रामः बाह्योपवनमास्थितः उद्धवं प्रेषयामास धृतराष्ट्रं बुभुत्सया सो अभिवन्द्याम्बिकापुत्रं विश्वं द्रोणं च बाह्लिकं दुर्योधनं च विधिवत् राममागतमब्रवीत् तेति प्रीताः तमाकर्ण्य प्राप्तं रामं सुहृत्तमं तम् अर्चयित्वा अभिययुः सर्वे मङ्गलपाणयः तं सङ्गमयथा न्यायं गामर्घ्यं च न्यवेदयन् तेषां ये तत्प्रभावक्याः प्रणेमुः शिरसा बलम् बन्धून् कुशलिनः श्रुत्वा पृष्ट्वा शिवमनामयं परस्परमथो रामः बभाषे अविक्लवं वचः उग्रसेन क्षितीशेषो यद्वा आज्ञापयत् प्रभुः तदव्यग्र धियः श्रुत्वा कुरुध्वं मा विलम्बितम् यद्यूयं भगवस्त्वेकं जित्वा धर्मेण धार्मिकम् अबध्नीता तदनृष्ये बन्धूनाम् ऐक्यकाम्यया वीर्यशौर्यबलोन्नद्धम् आत्मशक्तिसमं वचः कुरवो बलदेवस्य शम्योषु प्रकोपिताः अहो महच्चित्रमिदं कालगत्या दुरत्यया आरुरुक्षुत्युपानद्वै शिरो मुकुटसेवितम् एते यौनेन सम्बद्धाः सकशय्यासनाशनाः दृष्टयः तुल्यतां नीता अस्मद्दत्त नृपासनाः चामरव्यजने शङ्कं मातपत्रं च पाण्डुरं किरीटमासनं शय्यां भुजन्ति अस्मदुपेक्षया अलं यदूनां नरदेवलाञ्छनैः दातुः प्रतीपैः फणिनामिवामृतम् येऽस्मत्प्रसादोऽपि चिता हि यादवा आज्ञापयन्त्यद्य तत्र पापत कथमिन्द्रोऽपि कुरुभिः भीष्मद्रोणार्जुनादिभिः अदत्तम् अवरुन्धीत सिंहग्रस्तमिवोरणः श्रीशुक उवाच जन्मबन्धुश्रियोन्नद्धमदास्ते भरतर्षभ आश्राव्य रामं दुर्वाच्यम् असभ्याः पुरमाविशन् दृष्ट्वा कुरूणां दौशील्यं श्रुत्वा वाच्यानि चाच्युतः अवोचत् कोपसंरब्धः दुष्प्रेक्ष्य प्रहसन् मुहुः नूनं नानामदोन्नद्धाः शान्तिं नैच्छन्त्य साधवः तेषां हि प्रशमो दण्डः पशूनां लघुडो यथा
अहो यदूंसु संरब्धान् कृष्टं च कुपितं शनैः सान्त्वयित्वाहमेतेषां शममिच्छन्निहागतः तैमे मन्दमतयः कलहाभिरता कलाः तम्माम् अवज्ञाय मुहुः दुर्भाषान् मानिनो ब्रुवन् न उग्रसेन किल विभुः भोजवृष्ट्यन्धकेश्वरः शक्रादयो लोकपालाय देशानुवर्तिनः सुधर्माक्रम्यते येन पारिजोतो अमराङ्घ्रिपः आनीय भुज्यते सुसून किलाध्यासनार्हणः यस्य पादयुगं साक्षात् श्रीरूपास्ते अखिलेश्वरी स्तनार्हति किल श्रीशो नरदेव परीक्षदान् यस्याङ्घ्रिपङ्कजरजोऽखिल लोकपालैः मौल्युत्तमैर्धृतमुपासित तीर्थतीर्थम् ब्रह्मा भवोऽहम् अपि यस्य कलाकलायाः श्रीशोद्वहेम चिरमस्य नृपासनं क्व भुञ्जते कुरभिर्दत्तम् भूकण्ठम् मृष्टयः किल उपानः किल वयम् स्वयं तु कुरवः शिरः अहो ऐश्वर्यमत्तानामिव मानिनाम् असम्बद्धा गिरोरुक्षा कस्तकेतानुशासिता अद्य निष्कौरवीं पृथ्वीं करिष्यामीत्यमर्षितः गृहीत्वा ग्राहलमुत्तस्तौ दहन्निव जगत्त्रयम् लाङ्गलाग्रेण नगरम् उद्विदार्यं गजाह्वयम् विचकर्ष स गङ्गायां प्रहरिष्यन्नमर्षितः जलयानमिवाघूर्णं गङ्गायां नगरं पतत् आकृष्यमाणमालोक्य कौरवा जात सम्भ्रमाः तमेव शरणं जग्मुः सकुटुम्बा जिजीविषवः स लक्ष्मणं पुरस्कृत्य साम्बं प्राञ्जलयः प्रभुम् राम रामाखिलाधार प्रभावं न विधामते मूढानां न कुबुद्धीनां क्षन्तुम् अर्हस्यतिक्रमम् नित्यत्पत्यप्ययानां त्वम् एको हेतुनिराश्रयः लोकान् क्रीडनकानीश क्रीडतस्ते वदन्ति त्वमेव मूर्ध्निदमनन्तति लीलया भूमण्डलं बिभर्षीसहस्रमूर्धन् अन्ते च यस्मात्परिरुद्धविश्वः शेषोऽद्वितीयः परिशिष्यमानः कोपस्ते अखिल शिक्षार्थं न द्वेषा न च मत्सरात् बिभ्रतो भगवन् सत्त्वं स्थितिपालन तत्परः नमस्ते सर्वभूतात्मन् सर्वशक्तिधराव्यय विश्वकर्मन् नमस्तेस्तु त्वां वयं शरणं गताः श्रीशुक उवाच एवं प्रपन्नैः संविग्नैः वेपमानायनैर्बलः प्रसादितः सुप्रसन्नो मा वैष्टेत्यभयं ददो दुर्योधनः पारिवर्गं कुञ्जरान् षष्टिकायनान् ददौ च 12 शतानीयुतानि तुरङ्गमान् रथानां 6 सहस्राणि रौक्मानां सूर्यवर्चसां दासीनां निष्ककण्ठीनां सहस्रं दुहित्रिवत्सलः प्रगृह्यतु तं तत्सर्वं भगवान् सात्वतर्षभः ससुतः षष्ठुषः प्रागात् सुहृद्भिः अभिनन्दितः ततः प्रविष्टः स्वपुरं हलायुधः समेत्य बन्धून् अनुरक्तचेतसः शशंस सर्वं यदु पुङ्गवानां मध्ये सभायां कुरुषु स्वचेष्टितम् अद्यापि च पुरं ह्येतत् सूचयद् रामविक्रमं समुन्नतं दक्षिणतो गङ्गायाम् अनुदृश्यते। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे आस्तिनपुरकर्षण रूप संकर्षण विजयो नाम अष्टषष्टितमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।